योगार्हपत्यादानीय दक्षिणाग्निः प्रणीयते तस्मिन्नानाय्योथाग्नायी स्वाहा च हुतभुग्प्रिया। योगार्हपत्यादानीय दक्षिणाग्निः प्रणीयते तस्मिन्नानाय्योथाग्नायी स्वाहा च हुतभुग्प्रिया। ऋक्सामिधेनिधाया च या स्यादग्निसमिन्धने गायत्री प्रमुखं छन्दो हव्यपाके च रुह्पुमान्। ऋक्सामिधेनिधाया च या स्यादग्निसमिन्धने गायत्री प्रमुखं छन्दो हव्यपाके च रुह्पुमान्। आमिक्षा साश्रितोष्णेया क्षीरे स्याद्दधियो गतः धवित्रं व्यजनं तद्यत् रचितं मृगचर्मणा। आमिक्षा साश्रितोष्णेया क्षीरे स्याद्दधियो गतः धवित्रं व्यजनं तद्यत् रचितं मृगचर्मणा। पृषदाज्यं सदध्याज्ये परमान्नं तु पायसं हव्यकव्ये दैवपित्र्ये अन्ये पात्रं स्रुवादिकम्। पृषदाज्यं सदध्याज्ये परमान्नं तु पायसं हव्यकव्ये दैवपित्र्ये अन्ये पात्रं स्रुवादिकम्। ध्रुवोपभृज्जुहुर्नातु स्रुवो भेदाः सृचस्त्रियः उपाकृतः पशुरसौ योऽभिमन्त्र्यक्रतौ हतः। ध्रुवोपभृज्जुहुर्नातु स्रुवो भेदाः सृचः स्त्रियः उपाकृतः पशुरसौ योऽभिमन्त्र्यक्रतौ हतः। परम्पराकं शमनं प्रोक्षणं च वधार्थकं वाच्यलिङ्गाः प्रमीतोपसम्पन्नप्रोक्षिताः ते। परम्पराकं शमनं प्रोक्षणं च वधार्थकं वाच्यलिङ्गाः प्रमीतोपसम्पन्नप्रोक्षिताः ते। सान्नाय्यं हविरग्नौ तु हुतं त्रिषु वषट्कृतं दीक्षान्तो वभृथो यज्ञे तत्कर्मार्हेतु यज्ञियम्। सान्नाय्यं हविरग्नौ तु हुतं त्रिषु वषट्कृतं दीक्षान्तो वभृथो यज्ञे तत्कर्मार्हेतु यज्ञियम्। त्रिष्वथ क्रतुकर्मेष्टं पूर्तं खातादिकर्म यत् अमृतं विधसो यज्ञ शेषभोजनशेषयोः। त्रिष्वथ क्रतुकर्मेष्टं पूर्तं खातादिकर्म यत् अमृतं विधसो यज्ञ शेषभोजनशेषयोः। त्यागो विहापितं दानम् उत्सर्जनविसर्जने विश्राणनं वितरणं स्पर्शनं प्रतिपादनम्। त्यागो विहापितं दानम् उत्सर्जनविसर्जने विश्राणनं वितरणं स्पर्शनं प्रतिपादनम्। प्रादेशनं निर्वपणम् अपवर्जनमंहतिः मृतार्थे तदहेदानं त्रिषु स्यादौर्ध्वदेहिकम्। प्रादेशनं निर्वपणम् अपवर्जनमंहतिः
मृतार्थे तदहेदानं त्रिषु स्यादौर्ध्वदेहिकम् पितृदानं निवापस्याच्छ्राद्धं तत्कर्मशास्त्रतः अन्वाहार्यं मासिकेंशो अष्टमोऽह्नः कुतपोस्त्रियां पितृदानं निवापस्याच्छ्राद्धं तत्कर्मशास्त्रतः अन्वाहार्यं मासिकेंशो अष्टमोऽह्नः कुतपोस्त्रियां पर्येषणा परीष्टिश्चान्वेषणा च गवेषणा सनिस्त्वध्येषणा याज्ञा अभिशस्तिर्याचनार्थना पर्येषणा परीष्टिश्चान्वेषणा च गवेषणा सनिस्त्वध्येषणा याज्ञा अभिशस्तिर्याचनार्थना षट्तु त्रिष्वर्ध्यमर्घोऽर्थे पाद्यं पादाय वारिणी क्रमादातिथ्यातिथेये अतिथ्यर्थेऽत्र साधुना षट्तु त्रिष्वर्ध्यमर्घोऽर्थे पाद्यं पादाय वारिणी क्रमादातिथ्यातिथेये अतिथ्यर्थेऽत्र साधुनी स्युरावेशिक आगन्तुः अतिथिर्न गृहागते प्राघुणकश्च अभ्युत्थानं तु गौरवम् स्युरावेशिक आगन्तुः अतिथिर्न गृहागते प्राघूर्णिकः प्राघुणकश्च अभ्युत्थानं तु गौरवम् प्राघूर्णिकः प्राघुणकश्च अभ्युत्थानं तु गौरवम् वरिवस्यातु शुश्रूषा परिचर्याप्युपासना व्रज्याटाट्या पर्यटनं चर्यात्वीर्यापथे स्थितिः वरिवस्यातु शुश्रूषा परिचर्याप्युपासना व्रज्याटाट्या पर्यटनं चर्यात्वीर्यापथे स्थितिः उपस्पर्शस्त्वाचमनम् अथ मौनमभाषणं प्राचेतश्चादिकविः स्यात् मैत्रावरुणिश्च सह वाल्मीकश्चाथ गाधेयो विश्वामित्रश्च कौशिकः उपस्पर्शस्त्वाचमनम् अथ मौनमभाषणं प्राचेतसश्चादिकविः स्यान्मैत्रावरुणिश्च सह वाल्मीकश्चाथ गाधेयो विश्वामित्रश्च कौशिकः व्यासोद्वैपायनः पारशर्यः सत्यवतीसुतः आनुपूर्वी स्त्रियां वावृत् परिपाटीयनुक्रमः व्यासोद्वैपायनः पारशर्यः सत्यवतीसुतः आनुपूर्वी स्त्रियां वावृत् परिपाटीयनुक्रमः पर्यायश्चातिपातस्तु स्यात्पर्यय उपात्ययः नियमो व्रतमस्त्री तत् चोपवासादिपुण्यकम् पर्यायश्चातिपातश्च तु स्यात्पर्यय उपात्ययः नियमो व्रतमस्त्री तत् चोपवासादिपुण्यकम् औपवस्तं तूपवासो विवेकः पृथगात्मता स्याद्ब्रह्मवर्चसंवृत्ता अध्ययनर्थिरथाञ्जलिः औपवस्तं तूपवासो विवेकः पृथगात्मता स्याद्ब्रह्मवर्चसंवृत्ता
अध्ययनर्थिरथाञ्जलिः पाठे ब्रह्माञ्जलिः पाठे विप्रुषो ब्रह्मबिन्दवः ध्यानयोगासने ब्रह्मासनं कल्पे विधिक्रमौ पाठे ब्रह्माञ्जलिः पाठे विप्रुषो ब्रह्मबिन्दवः ध्यानयोगासने ब्रह्मासनं कल्पे विधिक्रमौ मुख्यः स्यात् प्रथमः कल्पो अनुकल्पस्तु ततोऽधमः संस्कारपूर्वे ग्रहणं स्यादुपाकरणं श्रुतेः मुख्यः स्यात् प्रथमः कल्पो अनुकल्पस्तु ततोऽधमः संस्कारपूर्वे ग्रहणं स्यादुपाकरणं श्रुतेः